श्री गणेशाय नमः। श्री राधाष्टकम्। नमस्ते श्रिये राधिकाये पराये, नमस्ते नमस्ते मुकुन्द प्रियाये। सदानन्दरूपे प्रसीद त्वमन्तः, प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचोरं समाराधयन्तीं। स्वदाम्नोदरं या बबन्धासुनिव्या, प्रपद्येनुदामोदरप्रेयसीं तां। दुराराध्यमाराध्य कृष्णं वसे त्वं, महाप्रेमपूरेण राधाभिधा भूः। स्वयं नाम कृत्या हरिप्रेम यच्छ, प्रपन्नाय मे कृष्णरूपे समक्ष्यम्। मुकुन्दस्त्वया प्रेमदौरेण बद्धः, पतङ्गो यथा त्वामनुभ्राम्यमाणः। उपक्रीडयन् हार्दमेवानुगच्छन्, कृपा वर्तते कारयातो मयेष्टिम्। व्रजन्तीं स्वबृन्दावने नित्यकालं, मुकुन्देन साकं विधायाङ्कमालं। सदा मोक्ष्यमाणा नुकम्पाकटाक्षै, श्रियं चिन्तये सच्चिदानन्दरूपाम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गी, महं व्याप्यमानां तनुस्वेदबिन्दुं। महाहार्द्रवृष्ट्या कृपापाङ्कदृष्ट्या, समालोकयन्तीं कदा त्वां विचक्षे। पदाङ्कावलोके महालालसौघं, मुकुन्दः करोति स्वयं ध्येयपादः। पदं राधिके ते सदा दर्शयान्त, हृदि तो नमन्तं किरद्रोचिषं मां। सदा राधिका नाम जिह्वाग्रतः स्यात्, सदा राधिकारूपमक्ष्यग्रयास्तां। श्रुतौ राधिका कीर्तिरन्तः स्वभावे, गुणाः राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकायाः प्रियायाः, पठेयुः सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि, सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकाये पराये, नमस्ते नमस्ते मुकुन्द प्रियाये। सदानन्दरूपे प्रसीद त्वमन्तः, प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचोरं समाराधयन्तीं। स्वदाम्नोदरं या बबन्धासुनिव्या, प्रपद्येनुदामोदरप्रेयसीं तां। दुराराध्यमाराध्य कृष्णं वसे त्वं, महाप्रेमपूरेण राधाभिधा भूः। स्वयं नाम कृत्या हरिप्रेम यच्छ, प्रपन्नाय मे कृष्णरूपे समक्ष्यम्। मुकुन्दस्त्वया प्रेमदौरेण बद्धः, पतङ्गो यथा त्वामनुभ्राम्यमाणः। उपक्रीडयन् हार्दमेवानुगच्छन् कृपावर्तते कारयातो मयेष्टिम्। व्रजन्तीं स्ववृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं सदा मोक्ष्यमाणानुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं महाहार्द्रवृष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे। पदाङ्कावलोके महालालशौघं मुकुन्दः करोति स्वयं ध्येयपादः पदं राधिके ते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतो राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकाये पराये नमस्ते नमस्ते मुकुन्द प्रियाये। सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचोरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धासुनिव्या प्रपद्येनु दामोदर प्रेयसीं तां। दुराराध्यमाराध्य कृष्णं वसे त्वं महाप्रेमपूरेण राधाभिधाभूः स्वयं नाम कृत्या हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्ष्यम्। मुकुन्दस्त्वया प्रेमदौरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमाणः उपक्रीडयन् हार्दमेवानुगच्छन् कृपावर्तते कारयातो मयेष्टिम्। व्रजन्तीं स्ववृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं सदा मोक्ष्यमाणानुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं महाहार्द्रवृष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे। पदाङ्कावलोके महालालशौघं मुकुन्दः करोति स्वयं ध्येयपादः पदं राधिके ते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां। सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतौ राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकाये पराये नमस्ते नमस्ते मुकुन्द प्रियाये। सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धासुनिव्या प्रपद्येनु दामोदर प्रेयसीं तां। दुराराध्यमाराध्य कृष्णं वसे त्वं महाप्रेमपूरेण राधाभिधा भूः। स्वयं नाम कृत्या हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्षं। मुकुन्दस्त्वया प्रेमदौरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमाणः। उपक्रीडयन् हार्दमेवानुगच्छन् कृपावर्तते कारयातो मयेष्टिम्। व्रजन्तीं स्ववृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं। सदा मोक्ष्यमाणा नुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं। महाहार्द्रविष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे। पदाङ्कावलोके महालालशौघं मुकुन्दः करोति स्वयं ध्येयपादः। पदं राधिके ते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां। सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतौ राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकाये पराये नमस्ते नमस्ते मुकुन्द प्रियाये। सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धासुनिव्या। प्रपद्येनु दामोदर प्रेयसीं तां दुराराध्यमाराध्य कृष्णं वसे त्वं महाप्रेमपूरेण राधाभिधाभूः स्वयं नाम कृत्या हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्ष्यं मुकुन्दस्त्वया प्रेमदौरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमाणः उपक्रीडयन् हार्दमेवानुगच्छन् कृपा वर्तते कारयातो मयेष्टिम् व्रजन्तीं स्वबृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं सदा मोक्ष्यमाणानुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम् मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं महाहार्द्रवृष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे पदाङ्कावलोके महालालसौघं मुकुन्दः करोति स्वयं ध्येयपादः पदं राधिके ते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतो राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकाये पराये नमस्ते नमस्ते मुकुन्द प्रियाये सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धम् स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धासुनिव्या प्रपद्येनु दामोदर प्रेयसीं तां दुराराध्यमाराध्य कृष्णं वसे त्वं महाप्रेमपूरेण राधाभिधाभूः स्वयं नाम कृत्या हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्ष्यं मुकुन्दस्त्वया प्रेमदौरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमाणः उपक्रीडयन् हार्दमेवानुगच्छन् कृपा वर्तते कारयातो मयेष्टिम् व्रजन्तीं स्वबृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं सदा मोक्ष्यमाणानुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम् मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं। महाहार्द्रवृष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे पदाङ्कावलोके महालालसौघं मुकुन्दः करोति स्वयं ध्येयपादः पदं राधिकेते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतौ राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकाये पराये नमस्ते नमस्ते मुकुन्द प्रियाये। सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धासुनिव्या प्रपद्येनु दामोदर प्रेयसीं तां। दुराराध्यमाराध्य कृष्णं वसे त्वं महाप्रेमपूरेण राधाभिधाभूः। स्वयं नाम कृत्या हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्ष्यम्। मुकुन्दस्त्वया प्रेमदौरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमाणः। उपक्रीडयन् हार्दमेवानुगच्छन् कृपावर्तते कारयातो मयेष्टिम्। व्रजन्तीं स्ववृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं। सदा मोक्ष्यमाणानुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं। महाहार्द्रवृष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे पदाङ्कावलोके महालालसौघं मुकुन्दः करोति स्वयं ध्येयपादः। पदं राधिकेते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां। सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतौ राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। नमस्ते श्रिये राधिकायै परायै नमस्ते नमस्ते मुकुन्द प्रियायै सदानन्दरूपे प्रसीद त्वमन्तः प्रकाशे स्फुरन्ति मुकुन्देन सार्धं स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं स्वदाम्नोदरं या बबन्धासुनिव्या प्रपद्येनुदामोदर प्रेयसीं तां दुराराध्यमाराध्य कृष्णं वसे त्वं महाप्रेमपूरेण राधाभिधा भूः स्वयं नाम कृत्या हरिप्रेम यच्छ प्रपन्नाय मे कृष्णरूपे समक्ष्यं मुकुन्दस्त्वया प्रेमदौरेण बद्धः पतङ्गो यथा त्वामनुभ्राम्यमाणः उपक्रीडयन् हार्दमेवानुगच्छन् कृपा वर्तते कारयातो मयेष्टिम् व्रजन्तीं स्वबृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालं सदा मोक्ष्यमाणानुकम्पाकटाक्षै श्रियं चिन्तये सच्चिदानन्दरूपाम् मुकुन्दानुरागेण रोमाञ्चिताङ्गी महं व्याप्यमानां तनुस्वेदबिन्दुं महाहार्द्रविष्ट्या कृपापाङ्कदृष्ट्या समालोकयन्तीं कदा त्वां विचक्षे पदाङ्कावलोके महालालसौघं मुकुन्दः करोति स्वयं ध्येयपादः पदं राधिके ते सदा दर्शयान्त हृदि तो नमन्तं किरद्रोचिषं मां सदा राधिका नाम जिह्वाग्रतः स्यात् सदा राधिकारूपमक्ष्यग्रयास्तां श्रुतो राधिका कीर्तिरन्तः स्वभावे गुणाः राधिकाया श्रिया एतदीये इदं त्वष्टकं राधिकायाः प्रियायाः पठेयुः सदैवं हि दामोदरस्य सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूलाः। श्री राधिकायै नमः।